विष्णुपादादिकेशान्तस्तोत्रम्। लक्ष्मीभर्तुर्भुजाग्रे कृतवसति सितं यस्य रूपं विशाला नीलाद्रेस्तुङ्गशृङ्गस्थितमिव रजनीनाथबिम्बं विभाति पायान्नः पाञ्चजन्यः सदिति कुलत्रासनैः पूरयन् स्वैः निध्वानैर्नीरदौघध्वनिसरिभवदैरम्बरं कम्बुराजः आहुर्यस्य स्वरूपं क्षणसुखमखिलं सूरयः कालमेतं ध्वान्तस्यैकान्तमन्तं यदपि च परमं सर्वधाम्नां च धामा चक्रं तच्चक्रपाणेर्दितिजतनुगलद्रक्तधाराक्तधारं शश्वन्नो विश्ववन्द्यं वितरतु विपुलं शर्मघर्मांशुशोभम् अव्यान्निर्घातघोरो बरिभुजपवनामर्मनात्मातमूर्ते रस्मान् विस्मेरनेत्र त्रिदशनुतिवचः साधुकारैः सुतारः सर्वं संहर्तुमिच्छो ररिकुलभुवनं स्फारविस्फारनादः संयत्कल्पान्तसिन्धौ शरसलिलघटा वार्मुचः कार्मुकस्य जीमूतस्यामभासा मुहुरपि भगवद्बाहुना मोहयन्ति युद्धेषु धूयमाना झटिति तटिति वालक्ष्यते यस्य मूर्तिः सोऽसिस्त्रासाकुलाक्ष त्रिदशरिपुवपुः सोणितास्वादतृप्तो नित्यानन्दाय भूयान् मधुमदनमनोनन्दको नन्दको नः कम्राकारा मुरारेः करकमलतले नानुरागाद्गृहीता सम्यग्वृत्ता स्थिताग्रे सपदि न सहते दर्शनं या परेषां राजन्ति दैत्यजीवा सवमदमुदिता लोहिता लेपनार्द्रा कामं दीप्तांशुकान्ता प्रदिशतु दयिते वास्य कौमोदकी नः यो विश्वप्राणभूतस्तनुरपि च हरेर्यानकेतु स्वरूपो यं संचिन्त्यैव सद्यः स्वयमुरगवधूवर्गगर्भाः पतन्ति चञ्चण्डोरुतुण्ड त्रुटितफणिवसा रक्तपङ्काङ्किताभ्यां वन्दे छन्दोमयं तं खगपतिममलस्वर्णवर्णं सुपर्णम् विष्णोर्विश्वेश्वरस्य प्रवरशयनकृत् सर्वलोकैकधर्ता सोऽनन्तः सर्वभूतः पृथ्वीमलयसा सर्ववेदैश्च वेद्यः साता विश्वस्य शश्वत् सकलसुररिपुध्वंसनः पापहन्ता सर्वज्ञः सर्वसाक्षी सकलविषभयात् पातु भोगेश्वरो नः वाग्भूगौर्यादिभेदैर्विदुरिह मुनयो यां यदीयैश्च पुंसां कारुण्यार्द्रैः कटाक्षैः सकृदपि पतितैः सम्पदस्यु समग्राः कुन्देन्दुस्वच्छमन्दस्मित मधुरमुखाम्भोरुहां सुन्दराङ्गीं वन्दे वन्द्यामशेषैरपि मुरभिदुरो मन्दिरामिन्दिरां तां यासूते सत्त्वजालं सकलमपि सदा सन्निधानेन पुंसो धत्ते या तत्त्वयोगात् चरमचरमिदं भूतये भूतजातम् धात्रीं स्थात्रीं जनित्रीं प्रकृतिमविकृतिं विश्वशक्तिं विधात्रीं विष्णोर्विश्वात्मनस्तां विपुलगुणमयीं प्राणनाथां प्रणौमि येभ्योऽसूयद्भिरुच्चैः सपदि पदमुरुत्यद्यते दैत्यवर्गैः येभ्यो धर्तुं च मूर्ध्ना स्पृहयति सततं सर्वगीर्वाणवर्गः नित्यं निर्मूलयेयुर्निचिततरममी भक्तिविघ्नात्मनां सः पद्माक्षस्याङ्घ्रि पद्मद्वयतलनिलयाः पांसवः पापपङ्कम्
रेखालेखादिवन्द्याश्चरणतलगताश्चक्र मत्स्यादिरूपाः स्निग्धाः सूक्ष्माः सुजाता मृदुललित तरक्षामसूत्रायमाणाः दद्युर्नो मङ्गलानि भ्रमरभरजुषा कोमलेनाब्धिजायाः कम्रेणाम्रेड्यमानाः किसलय मृदुना पाणिना चक्रपाणेः यस्मादाक्रामतोद्यां गुरुडमणिशिला केतुदण्डायमाना दास्योतं बभासे सुरसरिदमला वैजयन्तीव कान्ता भूयिष्ठो यस्तथान्यो भुवनगृहबृहत्स्तम्भ शोभां दधानः पातामेतौ पयोजोदर ललिततलौ पङ्कजाक्षस्य पादौ आक्रामद्भ्यां त्रिलोकीमसुरसुरपति तत्क्षणादेव नीतौ याभ्यां वैरोचनीन्द्रौ युगपदपि विपत्सम्पदोरेकधामा ताभ्यां ताम्रोदराभ्यां मुहुरहमजितस्यां चिताभ्यामुभाभ्यां प्राज्ञैश्वर्यप्रदाभ्यां प्रणतिमुपगतः पादपङ्केरुहाभ्यां येभ्यो वर्णश्चतुर्दः प्रथमत उदभूदादिसर्गे प्रजानां साहस्री चापि संख्या प्रकटमभिहिता सर्ववेदेषु येषां व्याप्ता विश्वम्भरायैरतिवितत तनोर्विश्वमूर्तेर्विराजो विष्णोस्तेभ्यो महद्भ्यः सततमपि नमोस्त्वङ्घ्रिपङ्केरुहेभ्यः विष्णोः पादद्वयाग्रे विमलनखमणिभ्राजिता राजितेयं राजीवस्येव रम्या हिमजलकणिकालङ्कृताग्रादलाली अस्माकं विस्मयार्हाण्यखिलजनमनः प्रार्थनीया हि सेयं दद्यादाद्यानवद्भ्या ततिरतिरुचिरा मङ्गलान्यङ्गुलीनां यस्यां दृष्ट्वा मलायां प्रतिकृतिममरा सम्भवन्त्यानमन्तः सेन्द्राः सान्द्रीकृतेर्घ्यास्त्वपरसुरकुला शङ्कयातङ्कवन्तः सा सद्यः सातिरेकां सकलसुखकरीं सम्पदं साधयेन्नश्चेञ्चच्चार्वंशुचक्राचरण नलिनयोश्चक्रपाणेर्नखाली पादाम्भोजन्मसेवा समवनतसुरव्रातभास्वत्किरीट प्रत्युप्तोच्चावचास्म प्रवरकरगणैश्चित्रितं यद्विभाति नम्राङ्गानां हरेर्नो हरिदुपल महाकूर्मसौन्दर्यहारिच्छायां श्रेयः प्रदाय प्रपदयुगमिदं प्रापयेत् पापमन्तं श्रीमत्यौ चारुवृत्ते करपरिमिलनानन्दहृष्टे रमायाः सौन्दर्याध्येन्द्रनीलोपलरचित महादण्डयोः कान्तिचौरे सूरेन्द्रैः स्तूयमाने सुरकुलसुखदे सूदितारातिसङ्घे जङ्घे नारायणीये मुहुरपि जयतामस्मदंहोहरन्त्यौ सम्यक् साख्यं विधातुं सममिव सततं जङ्घयोः ये भारीभूतोरुदण्डद्वयभरणकृतोत्तम्भभावं भजेते चित्तादर्शं विधातुं महितमिव सतां ते समुद्गायमाने वृत्ताकारे विधत्तां हृदि मुदमजितस्यानिशं जानुनीनः देवो भीतिं विधातुः सपदि विदधतौ कैटभाख्यं मधुं चाप्यारोप्यारूढगर्वावधि जलधिययोरादिदैत्यौ जघान वृत्तावन्योन्यतुल्यौ चतुरमुपचयं बिभ्रतावभ्रनीक ऊरु चारु हरेस्तौ मुदमतिशयिनीं मानसे नौ विधत्तां
पीतेन द्योतते यच्चतुरपरिहितेनाम्बरेणात्युदारं जातालङ्कारयोगं जलमिव जलधौ बाडभाग्निप्रभाभिः एतत्पातित्यदान्नो जघनमतिघना देवसोमाननीयं सातत्येनैव चेतो विषयमवतरत् पातु पीताम्बरस्य यस्या दाम्ना त्रिधाम्नो जघनकलितया भ्राजतेऽङ्गं यथाब्धेः मध्यस्थो मन्दराद्रिर्भुजगपतिमहाभोग सन्नद्धमध्यः काञ्ची सा काञ्चनाभा मणिवरकिरणैरुल्लसद्भिः प्रदीप्ता कल्यां कल्याणदात्री मम मतिमनिसं कम्ररूपा करोतु उन्नम्रं कम्रमुच्चैरुपचितमुदभूद्यत्र पत्रैर्विचित्रैः पूर्वं गीर्वाणपूज्यं कमलजमधुपस्यास्पदं तत्पयोजं तस्मिन्नीलास्मनीलैस्तरलरुचिजलैः पूरिते केलिबुद्ध्या नालीकाक्षस्य नाभि सरसि वसतु नश्चित्तहंसश्चिराय पातालं यस्य नालं वलयमपि दिशां पत्रपङ्क्तिर्नगेन्द्रान् विद्वांसः केसरालीर्विदुरिह विपुलां कर्णिकां स्वर्णशैलं भूयाद्गायत् स्वयंभू मधुकरभवनं भूमयं कामदं नो नालीकं नाभिपद्माकर भवमुरुतन्नागसेय्यस्य सौरेः आदौ कल्पस्य यस्मात् प्रभवति विततं विश्वमेतद्विकल्पैः कल्पान्ते यस्य चान्तः प्रविशति सकलं स्थावरं जङ्गमं च अत्यन्ताचिन्त्यमूर्तेश्चिरतरमजितस्यान्तरिक्षस्वरूपे तस्मिन्नस्माकमन्तःकरणमतिमुदा क्रीडतात् क्रोडभागे कान्त्यम्भः पूरपूर्णे लसदसितवलीभङ्गभास्वत्तरङ्गे गम्भीराकारनाभि चतुरतरमहावर्तशोभिन्युदारे क्रीडत्वानद्धहेमोदर दहनरुहा बाडभाग्निप्रभाढ्ये कामं दामोदरीयोदर सलिलनिधौ चित्तमत्स्यश्चिरं नः नाभीनालीकमूलादधिकपरिमळोन्मोहितानामलीनां माला नीले वयान्ति स्फुरति रुचिमती वक्त्रपद्मोन्मुखीया रम्या सा रोमराजिर्महितरुचिकरी मध्यभागस्य विष्णोः चित्तस्थामाविरंसीत् चिरतरमुचितां साधयन्तु श्रियं नः संस्तीर्णं कौस्तुभांशु प्रसरकिसलयैर्मुग्धमुक्ताफलाढ्यं श्रीवत्सोल्लासिफुल्ल प्रतिनववनमालाङ्कि राजद्भुजान्तं वक्षः श्रीवत्सकान्तं मधुकरनिकरश्यामलं सार्ङ्गपाणेः संसाराध्वस्रमान्तैरुपवनमिव यत्सेवितं तत्प्रपद्ये कान्तं वक्षोनितान्तं विदधदिवगलं कालिमाकालशत्रोरिन्दोर्बिम्बं यथाङ्को मधुप इव तरोर्मञ्जरीं राजते यः श्रीमान्नित्यं विधेयादविरलमिलितः कौस्तुभश्रीप्रतानैः श्रीवत्सः श्रीपते सश्रेय इव दयितो वत्स उच्चैः श्रियं नः सम्भूयाम्भोधिमध्यात् सपदि सहजया यश्रिया सन्निधत्ते नीले नारायणोरस्थल गगनतले हारतारोपसेव्ये आसा सर्वाः प्रकाशा विदधदपि दधच्चात्मभासान्यतेजां स्याश्चर्यस्याकरो नोद्युमणिरिव मणिः कौस्तुभस्योऽस्तु भूत्यै यावानुकूल्यात् सरति मणिरुचा भासमाना समाना साकं पमंसे वसति विदधति वासुभद्रं सुभद्रं
सारं सारङ्गसङ्घैर्मुखरितकुसुमामे च कान्ता माला मालालितास्मान् न विरमतु सुखैर्योजयन्ती जयन्ती हारस्योरुप्रभाभिः प्रतिनववनमालां सुभिः प्रांसुरूपैः श्रीभिश्चाप्यङ्गदानां कवलितरुचि यन्निष्कभाभिश्च भाति बाहुल्येनैव बद्धाञ्जलिपुटमजितस्याभियाचामहे तद्बन्धार्तिं बाधतां नो बहुविहतिकरीं बन्धुरं बाहुमूलं विश्वत्राणैकदीक्षास्तदनुगुणगुणक्षत्र निर्माणदक्षाः कर्तारो दुर्निरूपा स्फुटगुणयशसां कर्मणामद्भुतानां शार्ङ्गं बाणं कृपाणं फलकमरिगदा पद्मशङ्खासहस्रं बिभ्राणाशस्त्रजालं मम दधतु हरेर्बाहवो मोहहानिं कण्ठाकल्पोद्गतैर्यः कनकमयलसत्कुण्डलोद्धैरुदारैः उद्योतैः कौस्तुभस्याप्युरुभिः नृपचितश्चित्रवर्णो विभाति कण्ठाश्लेषे रमायाः करवलयपदैर्मुद्रिते भद्ररूपे वैकुण्ठे येऽत्र कण्ठे वसतु मम मतिः कण्ठभावं विहाय पद्मानन्दप्रदाता परिलसदरुण श्रीपरीताग्रभागः काले काले च कम्बो प्रवरसधरा पूरणेयः प्रवीणः वक्त्रौकाशान्तरस्थस्थिरयति नितरां दन्ततारौघशोभां श्रीभर्तुर्दन्तवासो द्युमणिरघुतमो नाशनायास्त्वसौ नः नित्यं स्नेहातिरेकान्निजकमितुरलं विप्रयोगाक्षमाय वक्त्रेन्दोरं तराले कृतवसतिरिवा भाति नक्षत्रराजिः लक्ष्मीकान्तस्य कान्ताकृतिरतिविलसन्मुग्धमुक्तावळिश्रीः दन्ताली सन्ततं सा नतिनुतिनिरता नक्षतान् रक्षतां नः ब्रह्मन् ब्रह्मण्यजिह्मामतिमपि कुरुषे देव सम्भावये त्वां शम्भो शक्र त्रिलोकीमवसि किममरैर्नारदाद्याः सुखं वः इत्थं सेवावनम्रं सुरमुनिनिकरं वीक्ष्य विष्णोः प्रसन्नस्यास्येन्दोरास्रवन्ति वरवचनसुधाह्लादयेन्मानसं नः कर्णस्थस्वर्णक्रमोज्ज्वल मकरमहाकुण्डलप्रोतदीप्यन् माणिक्यश्रीप्रतानैः परिमिलितमलिश्यामलं कोमलं यत् प्रोद्यत्सूर्यांशुराजन् मरकतमुकुराकारचोरन्मुरारेः गाढामागामिनीं नः शमयतु विपदं गण्डयोर्मण्डलं तत् वक्त्राम्भोजे लसन्तं मुहुरधरमणिं पक्वबिम्बाभिरामं दृष्ट्वा द्रष्टुं शुकस्य स्फुटमवतरतस्तुण्डदण्डायते यः घोणः सोणीकृतात्मा श्रवणयुगलसत्कुण्डलोस्रैर्मुरारेः प्राणाख्यस्यानिलस्य प्रसरणसरणिः प्राणदानाय न स्यात् दिक्कालौ वेदयन्तौ जगति मुहुरिमो संचरन्तौ रवीन्दु त्रैलोक्यालो प्रदीपावभिदधति ययोरेव रूपं मुनीन्द्राः अस्मानब्जप्रभेते प्रचुरतरकृपा निर्भरं प्रेक्षमाणे पाता माताम्रशुक्लासितरुचिरुचिरे पद्मनेत्रस्य नेत्रे पातात् पातालपातात् पतगपतिगतेर्भ्रूयुगं भुग्नमध्यं येनेषच्चालितेन स्वपदनियमिता सासुरा देवसङ्घाः नृत्यल्लालाटरङ्गे रजनिकरतनोरर्धखण्डावदाते कालव्यालद्वयं वा विलसति समया बालिका मातरं नः
लक्ष्माकारालकारि स्फुरदलिकशशाङ्कार्ध सन्दर्शमीलन्नेत्राम्भोज प्रबोधोत्सुक निभृततरालीन भृङ्गच्छटाभे लक्ष्मीनाथस्य लक्ष्मीकृतविबुधगणापाङ्ग बाणासनार्धच्छायेनो भूरिभूति प्रसवकुशलते भ्रूलते पालयेतां रुक्षस्मारेक्षु चापच्युत शरनिकरक्षीणलक्ष्मीकटाक्ष प्रोत्फुल्लत्पद्ममाला विलसितमहितस्फाटिकैशानलिङ्गं भूयाद्भूयो विभूत्यै मम भुवनपतेर्भ्रूलता द्वन्द्वमध्यादुत्थं तत्पुण्ड्रमूर्ध्वं जनिमरणतमः खण्डनं मण्डनं च पीठीभूतालकान्तं कृतमुकुटमहादेवलिङ्गप्रतिष्ठे लालाटे नाट्यरङ्गे विकटतरतटे कैटभारेश्चिराय प्रोद्घाट्यैवात्मतन्त्री प्रकटपटकुटीं प्रस्फुरन्ति स्फुटाङ्गं पट्वीयं भावनाख्यां चटुलमतिनटी नाटयेन्नाटिकां नः मालालीवालिधाम्नः कुवलयकलिता श्रीपतेः कुन्तलाली कालिन्द्यारुह्य मूर्ध्नो गलति हरशिरस्वर्धुनी स्पर्धयेव राहुर्वायाति वक्त्रं सकलशशिकलाभ्रान्तिलोलान्तरात्मा लोकैरालोच्यते या प्रदिशतु सततं साखिलं मङ्गलं नः सुप्ताकाराः प्रसुप्ते भगवति विबुधैरप्यदृष्टस्वरूपा व्याप्तव्योमान्तरालास्तरलमणिरुचा रञ्जिता स्पष्टभासः देहच्छायोद्गमाभारिपुवपुरगरु उष्णोष रोषाग्निधूम्याः केशाः केशिद्विषो नो विदधतु विपुलक्लेशपाशप्रणाशं यत्र प्रत्युप्तरत्न प्रवरपरिलसद् भूरिरोचिः प्रतानस्फूर्त्यां मूर्तिर्मुरारेर्द्युमणिशत चितव्योमवद्दुर्निरीक्ष्य कुर्वत्पारे पयोधि ज्वलनकृशशिखा भास्वदौर्वाग्निशङ्कां शश्वन्नः शर्मदि स्यात् कलिकलुषतमः पाटनं तत्किरीटं भ्रान्त्वा यदन्तस्त्रिभुवनगुरुरप्यब्धकोटिरनेका गन्तुं नान्तं समर्थो भ्रमर इव पुनर्नाभिनालीकनालात् उन्मज्जन्नूर्जितश्रीस्त्रिभुवनमपरं निर्ममे तत्सदृक्षं देहाम्भोधिः सदेयान् निरवधिरमृतं दैत्यविद्वेषिणो नः मत्स्यः कूर्मो वराहो नरहरिणपतिर्वामनो जामदग्न्यः काकुत्स्थः कंसघात् मनसि विजयायश्च कल्किर्भविष्यन् विष्णोरंशावतारा भुवनहितकरा धर्मसंस्थापनार्थाः पायासुर्मां तयेते गुरुतरकरुणाभारखिन्नाशयाये यस्माद्वाचो निवृत्ताः सममपि मनसा लक्षणामीक्षमाणाः स्वार्धालाभात् परार्धा व्यपगमकथनश्लाघिनो वेदवादाः नित्यानन्दं स्वसंविन्निरवधि विमलस्वान्त सङ्क्रान्तबिम्बच्छायापत्यापि नित्यं सुखयति यमिनो यत्तदव्यान्महो नः आपादादाच शीर्षाद्वपुरिदमनघं वैष्णवं यस्वचित्ते धत्ते नित्यं निरस्ताखिल कलिकलुषे सन्ततां तः प्रमोदं जुह्वज्जिह्वाकृशानौ हरिचरितहविस्तोत्रमन्त्रानुपाठैः तत्पादाम्भोरुहाभ्यां सततमपि नमस्कुर्महे निर्मलाभ्यां मोदात्पादादिकेशस्तुतिमिति रचितां कीर्तयित्वा त्रिधाम्नः
पादाब्ज द्वन्द्वसेवा समयनतमतिर्मस्तके नानमेद्यः उन्मुच्यैवात्मनैनो निचयकवचकं पञ्चतामेत्यभानोः बिम्बान्तर्गोचरं सप्रविशति परमानन्दमात्मस्वरूपं बिम्बान्तर्गोचरं सप्रविशति परमानन्दमात्मस्वरूपम् इति श्रीमदादिशङ्कराचार्य विरचिता विष्णुपादादिकेशान्तस्तोत्रम्।